महालक्ष्मी अष्टोत्तरशतनामावली लक्ष्मीमाते मातेची एकशे नावे ओम आदिशक्ते नमः ओम महादेवे नमः ओम अम्बिकाय नमः ओम परमेश्वर्ये नमः ॐश्वर्ये नमः ओम अनैश्वर्ये नमः ओम योगिन्ये नमः ओम सर्वभूतेश्वर्ये नमः ओम जपाय नमः ओम विजयन्ताय नमः ॐ जयन्ते नमः ॐ शाम्भवे नमः ॐ शान्ते नमः ॐ ब्राह्मे नमः ॐ ब्रह्माण्डधारिण्ये नमः ॐ महारूपाय नमः ॐ महामायाय नमः ॐ माहेश्वर्ये नमः ॐ लोकरक्षिण्ये नमः ॐ दुर्गाय नमः ॐ दुर्गपाराय नमः ॐ भक्तचिन्तामणे नमः ॐ वृत्तीये नमः ॐ सिद्धये नमः ॐ मूर्तये नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ मन्त्रमूर्तये नमः ॐ महाकाले नमः ॐ सर्वमूर्तिस्वरूपिणीये नमः ॐ वेदमूर्तये नमः ॐ वेदमूल्ये नमः ॐ वेदान्ताय नमः ॐ व्यवहारिण्ये नमः ॐ अनघाय नमः ॐ भगवतीये नमः ॐ रौद्राय नमः ॐ रौद्रस्वरूपिणे नमः ॐ नारायण्ये नमः ॐ नारसिंहे नमः ॐ नागयज्ञोपवितिन्ये नमः ॐ शङ्खचक्रगदानिन्ये नमः ॐ जटामुकुटशोभिन्ये नमः ॐ अप्रमणाय नमः ॐ प्रमाणाय नमः ॐ आदिमध्यावसानाय नमः ॐ पुण्यदाय नमः ॐ पुण्योपचारिण्ये नमः ॐ पुण्यकीर्ते नमः ॐ स्तुताय नमः ॐ विशालाक्षे नमः ॐ गम्भीराय नमः ॐ ॐपान्विताय नमः ॐ कालरात्रिये नमः ॐ अनल्सिद्धे नमः ॐ कमलाय नमः ॐ पद्मवासिन्ये नमः ॐ महासरस्वती नमः ॐ मनसिद्धये नमः ॐ मनोयोगिन्य नमः ॐ मातङ्गिन्ये नमः ॐ चण्डमुण्डघातिन्ये नमः ॐ दैत्यदानवनाशिन्य नमः ॐ मेषज्योतिषिये नमः ॐ परं ज्योतिषे नमः ॐ आत्मज्योतिषे नमः ॐ सर्वज्योतिस्वरूपिण्ये नमः ॐ सहस्रमूर्ते नमः ॐ शर्वाण्ये नमः ॐ सूर्यमूर्तिस्वरूपिणीये नमः ॐ आयुर्लक्ष्मीये नमः ॐ विद्यालक्ष्मीये नमः ॐ सर्वलक्ष्मीप्रदाय नमः ॐ विचक्षणाय नमः ॐ क्षीरार्णवासिन्ये नमः ॐ वागीश्वर्ये नमः ॐ वाक्सिद्ये नमः ॐ अज्ञानज्ञानगोचराय नमः ॐ बलाय नमः ॐ परमकल्याणये नमः ॐ भानुमण्डलवासिन्ये नमः ॐ अव्यक्ताय नमः ॐ व्यक्तरूपाय नमः ॐ अव्यक्तरूपाय नमः ॐ अनन्ताय नमः ॐ चन्द्राय नमः ॐ चन्द्रमण्डलवासिन्य नमः ॐ चन्द्रमण्डलमण्डिताय नमः ॐ भैरवे नमः ॐ परमानन्दाय नमः ॐ शिवाय नमः ॐ अपराजिताय नमः ॐ ज्ञानप्रदाय नमः ॐ ज्ञानवत्ये नमः ॐ ज्ञानमूर्ते नमः ॐ कलावतये नमः ॐ स्मशानवासिन्ये नमः ॐ मात्रे नमः ॐ परमकारुणिकाय नमः ॐ घोषवत्ये नमः ॐ दारिद्र्यहारिण्ये नमः ॐ शिवतेजुमुखे नमः ॐ विष्णुवल्लभाय नमः ॐ केशविभुष्टाय नमः ॐ कुर्माय नमः ॐ महिषासुरघातिन्ये नमः ॐ सर्वरक्षाय नमः ॐ महाकाल्ये नमः ॐ श्रीमहालक्ष्म्ये नमः आनेन अष्टोत्तरशतसङ्ख्याकजपाभिषेकर्मणा भगवती श्रीमहालक्ष्मीः प्रियतां श्रीसरस्वती च प्रियताम् श्री श्री महालक्ष्मी श्रीमहालक्ष्मीचरणार्पणमस्तु श्री समर्थ चरणार्पणमस्तु